श्रीयोगशान्तिप्रदं गणाधीशस्तोत्रम् करदम् उवाच केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने यः आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तददे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीश चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने यः आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तददे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीश चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने यः आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तददे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः।
चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्व जनार्दन कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने यः आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तददे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्व जनार्दन कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने यः आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तददे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यत्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्व जनार्दन कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने यः आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं
गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तददे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्व जनार्दन कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने यः आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तददे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम् केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्व जनार्दन कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने यः आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तददे गजशब्दाख्यं शिरस्तेन गजाननः त्रिविधं भेदयुक्तं यद्खण्डं वैतुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्
केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने यः आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तददे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत्खण्डं वै तुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीश चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने यः आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तददे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत्खण्डं वै तुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च मोहधारका। तयोः स्वामी गणाधीश चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया। पञ्चधा चित्तमुत्सर्ज तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः। तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। केनोपायेन भुवस् योगशान्तिः प्रलभ्यते तदर्थं पूजनीयं किं तदस्व जनार्दन। कपिल उवाच गणेशभजनं मुख्यं शान्तियोगप्रदं मतं योगाकारस्वरूपं तं ब्रह्मेशं भजमानद। सर्वादिः सर्वपूज्योऽयं सर्वाधारो महामुने यः आदिः प्रलयान्ते स तिष्ठति शास्त्रसम्मतं। ज्येष्ठराजं गणेशानं वेदेषु प्रवदन्ति तं गणः समूहरूपाश्च तेषां स्वामी प्रकथ्यते। नानाजगत्स्वरूपं वेदेहरूपं कृतं मुने नानाब्रह्ममयं तेन शिरः कृतं महात्मना। यस्माज्जातमिदं यत्र हान्ते गच्छति महामते तददे गजशब्दाख्यं शिरस्तेन गजाननः। त्रिविधं भेदयुक्तं यत्खण्डं वै तुरीयकं तयोर्योगे गणेशोऽयं देहमस्तकयोर्गतः। चित्तं पञ्चविधं प्रोक्तं तत्र मोहश्च पञ्चधा मोहरूपा महासिद्धिर्बुद्धिश्च
बुद्धिश्च मोहधारका तयोः स्वामी गणाधीश चित्ते नित्यं प्रतिष्ठितः चिन्तामणिर्महाभागो लभ्यते योगसेवया पञ्चधा चित्तमुत्सर्ज तदश्चर्यं तथैव च योगः शान्तिमयः सद्यः प्राप्यते ब्रह्मणस्पतिः तस्मात् तं भज मन्त्रेण काक्षरेण महामुने तेन तुष्टो गणेशानो योगं दास्यति शान्तिदम्। इति श्री मुद्गल पुराणान्तर्गतं श्री गणाधीश स्तोत्रम् श्री गणेशार्पणमस्तु। ओम गंगणपते नमः।